पतिस्त्वं सर्वस्य श्रुतिशिरसि रुद्रस्य वचसा। नमो वाक्यैर्वक्ति प्रमथपति भक्ताश्च नभसाम्। वदत्येवं वेदो शिवहर्भवाद्यैश्च वचनैष्कथम् त्वन्ने तुल्यां परमशिव शेषा हि विहिताः। यतो जाता सर्वे विधि हरे हरेन्द्रार्कमरुतो दिशां नाथा रुद्रा गिरिनिन्दिसमुद्रा ग्रहगणाः यमध्यास्ते विश्वं सुरनरवरं कर्म विविधम् महाभूतैशान्ते विलयति महेशे शिवतरे भुवन गगनसंस्थं कोशकाशं महेशं सिततर्मृदुकायं कल्पितं वेदसङ्घर् दृढतरयमि चित्त छेदकोशैकगम्यम् विलपनमधुराते सच्चिदानन्दशब्दे अहमहमिति सर्वप्रत्ययात्मानमाराद्विमृशत करुणानाव्यमाने हि साम्यम्। हिरण्यबाहुं सुहिरण्यसन्दृशं गूढं सदानन्दघनं महेशं प्रियं प्रियारां च सबाह्यमान्तरं तं व्योमकेशं परमं च कञ्चकम् देवमीशमगजामनोहरं कार्यकारणपरम्पराततं वृक्षबीजमिव वृक्षविस्तरैरेक एव भगवान् बहुत्वदृक्। अपारमीशान चरित्रमेतत्कथं च वर्णात्मकतामियान्मुने रूपावलोकेऽपि स्वरूपभाग् भवेद्यथा स्वभक्तैर्लक्षणं यथाब्धौ। भुवन गगनसंस्थं कोशकाशं महेशं सिततर्मृदुकायं कल्पितं वेदसङ्घैरं दृढतरयमि चित्त छेदकोशैकगम्यम् विलपनमधुराद्यै सच्चिदानन्दशब्दै।